प्रातारथो नवो योजिसस्निश्चतुर्युगस्त्रिकाशस् सप्तरश्मिः दशारित्रो मनुष्यस्वरुषाः स इष्टिभिर्मतिभिरं ह्योभूल् सास्मा अरं प्रथमं स द्वितीयमुतो तृतीयं मनुषस्सहोता अन्यस्या गर्भमन्य ऊजनन्दसो अन्येभिः स च तेजेऽन्यो वृषा हरीनुकं रथ इन्द्रस्य योजमायै सूक्तेन वचसा नवेनः मोषुत्वामत्र बहवो हि विप्रानिरीरमन्यजमानासो अन्ये आद्वाभ्यां हरिभ्यामिन्द्रयाह्या चतुर्भिरा षट्भिर्हूयमानः आष्टाभिर्दशभिः सोमपेयमयं सुतः सुमखमामृधस्का आविंशत्यात् त्रिंशतायाः ह्यर्बाङा चत्वारिंशता हरिभिर्युजानाः आपञ्चाशता सुरथेभिरिन्द्रा षष्ट्या सप्तत्या सोमपेयम् आशीत्या नवत्याया ह्यर्बाङा शतेन हरिभिरुह्यमानः अयं हि तेषु नहोत्रेषु सोम इन्द्रत्वाया परिषिक्तो मदायः मम ब्रह्मेन्द्रया ह्यच्छा विश्वा हरीधुरिधिष्वा रथस्याः पुरुत्रा हि विहव्यो बभूथास्मिञ्छूरसवने मादयस्वाः नम इन्द्रेण सख्यं वियोषदस्मभ्यमस्य दक्षिणा दुहीताः उपज्येष्ठे वरूथे गभस्तौ प्राये प्राये जिगीवां सस्यामाः नूनं साते प्रतिवरञ्जरि त्रे दुही यदिन्द्रदक्षिणामघोनी शिक्षास्तोतृभ्यो मातिध भगोनो बृहद्वदेम विदथे सुवीरा।